सप्तमस्कन्धः अथ चतुर्दशोऽध्यायः 14th chapter। युधिष्ठिर उवाच गृहस्थ एतां पदवीं विधिना येन चाञ्जसा याति देवर्षे ब्रूहि मादृशो गृहमूढधीः। नारद उवाच गृहेषु अवस्थितो राजन् क्रिया कुर्वन् गृहोचिताः वासुदेवार्पणं साक्षात् उपासीत महामुनीन् शृण्वन् भगवतो भीक्ष्णम् अवतारकथामृतं श्रद्धदानो यथा कालम् उपशान्तजनावृतः सत्सङ्गाचनकैसङ्गम् आत्मजायात्मजादिषु विमुच्येन्मुच्यमानेषु स्वयं स्वप्नवदुत्थितः यावदर्थमुपासीनः देहे गेहे च पण्डितः विरक्तः रक्तवत्तत्र त्रिलोके नरताम्यसेत् ज्ञातयः पितरौ पुत्रा भ्रातरः सुहृदो परे यद्वदन्ति यदिच्छन्ति च अनुमोदेत निर्ममः दिव्यं भौमं च अन्तरिक्षं वित्तमच्युतनिर्मितं तत्सर्वम् उपभुञ्जान एतत् कुर्यात् स्वतो बुधः यावद्भ्रियेत जठरं तावत् स्वत्वं हि देहिनाम् अधिकं योऽभिमन्येत सस्तेनो दण्डमर्हति मृगाउष्ट्रकरमर्काखु सरीसृप्खगमक्षिकाः आत्मनः पुत्रवत् पश्येत् तैरेषामन्तरं कियत् त्रिवर्गं नातिकृच्छ्रेण भजेत गृहमेध्यपि यथा देशं यथा कालं यावद्धैवोपपादितम् अश्वाघान्ते वसायिभ्यः कामान् संविभजेद्यथा आत्मनोदारां ऋणां स्वत्वग्रहो यतः जह्याद्यदर्थे स्वप्राणात् हन्यात्वा पितरं गुरुं तस्यां स्वत्वं स्त्रियां जह्यात् यस्तेन हि अजितोजितः कृमिविद्भस्मनिष्टान्तं क्वेदं तुच्छं कलेवरं क्वददीयरतिर्भार्या क्वायमात्मानभश्चदिः सिद्धैर्यज्ञावशिष्टार्थैः कल्पये धृत्तिमात्मनः शेषे स्वत्वं त्यजन् प्राज्ञः पदवीं महतामियात् दैवान् ऋषीन् ऋभूतानि पितॄन् आत्मानमन्वहं स्ववृत्त्या गतवित्तेन यजेत पुरुषं पृथक् यर्ह्यात्मनोऽधिकाराध्याः सर्वासुर्यज्ञसम्पदः वैतानिकेन विधिना अग्निहोत्रादिना यजेत् न अग्निमुखतः अयं वै भगवान् सर्वयज्ञभुक् युज्येतः विशाराजन् यथा विप्रमुखे हुतैः तस्माद् ब्राह्मणदेवेषु मर्त्यादिषु यथार्हतः तैस्ते कामैर्यजस्वैनं क्षेत्रज्ञं ब्राह्मणाननु कुर्यादापरपक्षीयं मासिः प्रौष्टपदे द्विजः श्राद्धं पित्रोर्यथा वित्तं तद्बन्धूनां च वित्तवान् अयने विशुभे कुर्यात् व्यतिपाते दिनक्षगे चन्द्रादित्योपरागे च द्वादशी श्रवणेषु च तृतीयायां शुक्लपक्षे नवम्याम् अथ कार्तिके चतस्रिष्वपि अष्टकासु हेमन्ते शिशिरे तथा माघे च सितसप्तम्यां मघाराकासमागमे राकया चानुमत्या वा मासर्क्षाणि युतान्यपि द्वादश्याम् अनुराधा स्यात् श्रवणः तिस्र उत्तराः तिसृष्वेकादशी वा आसुजन्नक्षश्रोण्ययोगयुक् तयेते श्रेयसः काला ऋणां श्रेयो विवर्धनाः
कुर्यात् सर्वात्मनैतेषु श्रेयो मोघं तदायुषः येषु स्नानं जपो होमः व्रतं देवद्विजार्चनं पितृदेवनृभूतेभ्यः यद्दत्तं तदध्यनश्वरं संस्कारकालो जायाया अपत्यस्य आत्मनस्तथा प्रेतसंस्थावृताश्च कर्मणि अभ्युदये नृप अत देशान् प्रवक्ष्यामि धर्मादिश्रेय आवहान् स वै पुण्यतमो देशः सत्पात्रं यत्र लभ्यते बिम्बं भगवतो यत्र सर्वमेतच्चराचरं यत्र ह ब्राह्मणकुलं तपोविद्यादयान्वितं यत्र यत्र हरेरर्चा स देशश्रेयसाम्पदं यत्र गङ्गादयो नद्यः पुराणेषु च विश्रुताः सरांसि पुष्करादीनि क्षेत्राणि अर्हाश्रितान्युत कुरुक्षेत्रं गयशिरः प्रयागः पुलः श्रवः नैमिषं फाल्गुणं सेतुः प्रभासोतकुशस्थली वाराणसी मधुपुरी पम्पा बिन्दुसरस्तथा नारायणाश्रमो नन्दा सीतारामाश्रमादयः सर्वे कुलाचला राजन् महेन्द्रमलयादयः एते पुण्यतमा देशा हरेः अर्चाश्रिताश्च ये एतान् देशान् निषेवेत श्रेयस्कामो ह्यभीक्ष्णशः धर्मो धर्मः अत्रेहितः पुंसां सहस्राधिपलोदयः पात्रं तु अत्र निरुक्तं वै कविभिः पात्रवित्तमैः हरिरेवैक उर्वीश यन्मयं वै चराचरं देवर्षि अर्हत्सु वै सत्सु तत्र ब्रह्मात्मजादिषु राजन्यदग्रपूजायां मतः पात्रतयाच्युतः जीवराशिभिराकीर्ण आण्डकोशाङ्घ्रिपो महान् तन्मूलत्वात् अच्युतेज्या सर्वजीवात्मतर्पणं पुराण्यन्येन सृष्टानि नृतिर्यगृषिदेवताः शेते जीवेन रूपेण पुरेषु पुरुषो ह्यसौ तेष्वेषु भगवान् राजन् तारतम्येन वर्तते तस्मात् पात्रं हि पुरुषः यावानात्मा यथेयते दृष्ट्वा तेषामितो नृणाम् अवज्ञान आत्मतां नृप त्रेतादिषु हरेरर्चा क्रियाये कविभिः कृता ततो वर्चायां हरिं केचित् संश्रद्धाय सपर्यया उपासत उपास्तापि नार्थदा पुरुषद्विषा पुरुषेषु अपि राजेन्द्र सुपात्रं ब्राह्मणं विदुः तपसा विद्यया तुष्ट्या धत्ते वेदं हरेस्तनुं ननु अस्य ब्राह्मणा राजन् कृष्टस्य जगदात्मनः पुनन्तः पादरजसा त्रिलोकीं दैवतं महत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे सदाचारनिर्णयो नाम चतुर्दशोऽध्यायः। श्री हरये नमः, श्री हरये नमः, श्री हरये नमः। गोपिका जीवनस्मरणं गोविंद गोविंद। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।